हृदय कमल मध्ये राजितं निर्विकल्पं सदा सदखिल भेदातीतमेक स्वरूपं प्रकृति विकृति शून्यं नित्यमानंदमूर्तिं विमल परमहंसं रामकृष्णं भजामः विमल परमहंसं रामकृष्णं भजामः। जीवः जगत् माया सर्वमपि देवः एव प्रतिवेशी। तर्हि एतत् जगत् माया इति किमर्थम् उच्यते? श्रीरामकृष्णः यावदवधि भगवत् साक्षात्कारः न प्राप्यते तावदवधि नेति नेति मार्गम् अनुसृत्य एतत् जगत् त्यक्तव्यम्। किन्तु येन भगवत् साक्षात्कारः प्राप्तः अस्ति सः एतत् सर्वं देवः एव इति जानाति। ईश्वरः माया जीवः जगत् एतत् सर्वं देवः एव इति बोधः तस्य भवति। कपित्थफलम् इत्युक्ते किम्? केवलं तस्य फलस्य सारः वा? न, तस्य फलस्य अन्तस्तनसारः बीजानि उपरितनकरङ्कः एतानि सर्वाणि साकल्येन कपित्थफलम् इति कथ्यते। करङ्कः एतज्जगत् इव बीजानि इव जीवाः। विचारावस्थायां मनुष्यः भावयति यत् जीवः जगच्च अनात्मा अवस्तु इति। तत्समये बोधः भवति यत् सारः एव सत्यं वस्तु, करङ्कः बीजानि च अवस्तु इति। किन्तु विचारावसानानन्तरं साकल्येन तैः त्रिभिः वस्तुभिः एकं पूर्णं वस्तु जातमस्ति। यस्मात् वस्तुनः सारः उद्भूतः अस्ति तस्मादेव वस्तुनः करङ्कः बीजानि च उद्भूतानि सन्ति इति बोधः भवति। कपित्थफलस्य तथ्यस्वरूपम् अवगन्तुं करङ्कबीजसारत्रयम् अपि गणनीयं भवति। तथा एव जीवः जगत् माया सर्वमपि देवः एव। एतत् अनुलोमविलोम च तक्रस्य एव नवनीतं, नवनीतस्य एव तक्रम्। तक्रम् इत्येतदपि भवेदेव, नवनीतम् इत्येतदपि भवेदेव। नवनीतम् इत्येतदस्ति चेत् तक्रमपि भवेदेव। आत्मा इति अस्ति चेत् अनात्मवस्तु अपि भवेत् एव।
ईश्वररूपेण यः व्यक्तः अस्ति सः एव एतत् जीवजगद्रूपेण व्यक्तः अस्ति येन भगवत् साक्षात्कारः प्राप्तः अस्ति तेन माता पिता शिशुः प्रतिवेशी जीवजन्तुः उत्तमम् अधमं शुद्धम् अशुद्धं समस्तम् अपि देवः एव इति ज्ञायते। पापपुण्ये इति प्रतिवेशी, तर्हि पापपुण्ये इति न स्तः वा? श्रीरामकृष्णः, ते स्तः, ते न स्तः च। देवः मनुष्ये अहं तत्त्वं यदि स्थापितवान् भवति तर्हि सः तस्मिन् भेदबुद्धिम् अपि पापपुण्यज्ञानम् अपि उत्तमाधमज्ञानम् अपि स्थापितवान् भवति, किन्तु सः केवलं कतिपयेषामेव अहङ्कारं सम्पूर्णतया निष्कासयति, तदा ते पापपुण्ये उत्तमाधमे तीर्त्वा गच्छन्ति। यैः भगवद्दर्शनं न प्राप्तमस्ति तेषु उत्तमम् अधमम् इत्यादि भेदज्ञानं भवत्येव। भगवत्साक्षात्कारप्राप्त्यनन्तरम् अपि यदि देवः इच्छति तर्हि सः भक्तस्य हृदये दास अहङ्कारं स्थापयति। तस्याम् अवस्थायां भक्तः अहं दासः त्वं प्रभुः इति वदति। तस्मै केवलं भगवत्कथाः भगवत्कार्याणि च रोचन्ते। भगवद्विमुखजनानां सहवासः तस्मै न रोचते। भगवत्सम्बद्धकार्यं विना अन्यत् किमपि तस्मै न रोचते। ईदृशभक्तेभ्यः अपि देवः भेदबुद्धिं ददाति इति त्वया स्पष्टतया इदानीं ज्ञातं स्यात्।